सोमहिन्द्राय वातवे अस्येन्द्रो मदेश्वावृत्रा विश्वावृत्राणि दिग्गते शूरो मघाचामंहते पवत्पदेव वीरति पवित्रं स्वपरं ध्याः इन्द्राविन्दो वृषावीशा आवत्यस्वमयुक्तरोकृतेन्दोर्जुन्नवत्तमः आयो निन्दर्णसिस्सादः अदक्षतः प्रियं मधुधारा सुतस्य वेदसाः अपोवासिष्टसुक्रतोः महात्मं स्वामहीरं वापो अर्षन्ति सिन्धावः यद्गोविर्वासयिष्यते समुद्रो सुमादे विष्टम्बो धर्मो दिवः सोमः पवित्रे अस्मयोः अतो धर्माणि धारयन् इत्तो कर्माणि पश्यतो मृगाणि मस्पृते इन्द्रस्य युद्धस्तका तद्विष्टो परमं पदं सदा पश्यन्ति सूरयाः दिवि वचक्षुरातम् हरि ओम् सहस्राक्षीरसा पुरोषत्सहस्राक्षसहस्रामात् तभो विश्वतो वृत्तास्य आद्यक्षात् सर्वतरजत्सामानि जग्निरे गन्धां सुजग्निरे तस्मात् युक्तस्मादजायत तस्मादस्मादजायन्त एकेशो मया जातः गावो जग्निरे तस्माज्जाता गावयाः यत्पुरोषं यदा दुष्कटिता व्याकल्पयन् मुखं किमस्य कौमाहो गावो रोपादामुच्यते ब्राह्मणोऽस्य मुखामासीत् बाहुराजन्यकृतः जातवेदो लक्ष्मीर्वरपगामिनी यस्यां जयं तावश्वं पुरुषारहम् अश्वपूर्वं ततो विष्णं यत्रामस्तानि अति